सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः श्रीहरिहरपुत्रय्यप्प स्वामिने नमः इति क्षीरेण स्नापयामि धूपं दीपं नैवेद्यं धूपोहारति धूपं नैवेद्यं धूपोहारति अय्यप्प स्वामी शरणं शरणं शरणमय्यप्प स्वामिये शरणं शरणमय्यप्प शरणं शरणं शरणमय्यप्प स्वामिये शरणं शरणमय्यप्प शरणं अय्यप्प
గురు సాగులందరికీ అతి సాగులందరికీ అతి సాగులందరికీ योपामायतनं वेद आयतनान् भवति वायुना अपामायतनो आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनो आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनो आयतनवान् भवति यो मुष्यदपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यदपत आयतनो आयतनवान् भवति य एवं वेद योपामायतनं वेद यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आवदे य एवं वेद योपामायतनं वेद आयतनवान् नक्षत्राणि वा अपामायतनो आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनो आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनं भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनो आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनं वेद आयतनवान् भवति पुष्पाभिषेक